श्रीगणेशाय नमः। अथ श्रीगणेश चतुर्युगावतार स्तोत्रम्। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम। षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः। गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम्। अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत्। युगे दशभुजः पूर्वे सिंहारूढो विनायकः। द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः। मयूरेश इति ख्यातो नानादैत्यनिबर्हणः। तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः। गजानन इति ख्यातो धूम्रवर्णः कलौ युगे। धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः। एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम। षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः। गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम्। अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत्। युगे दशभुजः पूर्वे सिंहारूढो विनायकः। द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः। मयूरेश इति ख्यातो नानादैत्यनिबर्हणः। तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः। गजानन इति ख्यातो धूम्रवर्णः कलौ युगे। धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः। एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम। षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः। गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम्। अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत्। युगे दशभुजः पूर्वे सिंहारूढो विनायकः। द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः।
मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत्
चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते
यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वम् यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वम् यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्मा स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वम् यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी
दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम। षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः। गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम्। अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत्। युगे दशभुजः पूर्वे सिंहारूढो विनायकः। द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः। मयूरेश इति ख्यातो नानादैत्यनिबर्हणः। तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः। गजानन इति ख्यातो धूम्रवर्णः कलौ युगे। धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः। एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम। षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः। गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम्। अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत्। युगे दशभुजः पूर्वे सिंहारूढो विनायकः। द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः। मयूरेश इति ख्यातो नानादैत्यनिबर्हणः। तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः। गजानन इति ख्यातो धूम्रवर्णः कलौ युगे। धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः। एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम। षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः। गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम्। अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत्। युगे दशभुजः पूर्वे सिंहारूढो विनायकः। द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः। मयूरेश इति ख्यातो नानादैत्यनिबर्हणः।
तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा। मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत्
युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वं यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन
त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वम् यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा मुनिरुवाच गौरितेयं सुतो ब्रह्म स्वरूपो भासते मम षट्चक्रभेदनरता योगनिष्ठा महर्षयः वायुभक्षा उपासन्ते यं ते सोऽयं तवात्मजः गुणत्रयविभेदेन त्रितनुस्त्रिक्रियाकरः यत्सत्तयाथ शेषोऽपि वहते मस्तके भुवम् अणुरूपः स्थूलरूपः सप्तविंशतितत्त्वकृत् चेतनाचेतनं विश्वम् यद्रूपं सर्वकर्मकृत् युगे दशभुजः पूर्वे सिंहारूढो विनायकः द्वितीये षड्भुजो बर्हि वाहनः शशिसन्निभः मयूरेश इति ख्यातो नानादैत्यनिबर्हणः तृतीये तु युगे देवो रक्तवर्णश्चतुर्भुजः गजानन इति ख्यातो धूम्रवर्णः कलौ युगे धूमकेतुरिति ख्यातो द्विभुजः सर्वदैत्यः एतस्य रक्षणं गौरी दैत्येभ्यः कुरु सर्वदा श्रीगणेशार्पणमस्तु।